तामर शिरस्तटे रत्नदीप्ति तुया विभासि चरणाम्बुजयुग्ममीशम् अर्हन्ते मुन्नते पदे पदे माभिनमे तन्मूर्ति शोधदभिषेक विधिं करिष्ये। अथ पौराणिक देववंदनायां पूर्वाचार्य कवण सकर्षार्थम भाव पूजा वंदना स्तव समेतम श्री पंच महागुरु भक्ति वत्सर काय सर्गम कुर्वेहम। मस्दितरा प्रतिमा जिनस्य संस्नापयन्ति पुरहूत मुखादयष्टा सद्भाव लब्धि समयादि निमित्त योगा तत्त्वेव मुज्ज्वल धिया कुसुमं क्षिपामि दिव्य पुष्पांजलि क्षिपामि। श्रीकार बनाएंगे, श्री बनाना वैसे ही श्री बनाना है केसर से। हाँ, श्रीपीठ क्लप्ते विशदाक्षतोदयी श्री प्रस्तरे पूर्ण शशांक कल्पै श्रीवर्तके चन्द्रमसीति वार्तां सत्यापयन्ते श्रेयां लिखामि। ओम ह्रीं अर्हं श्रीकारलेखनं करोमि। पांडुशिला को स्पर्श करो। कनकाद्रिनिभं कम्रं पावनं पुण्यकारणं स्थापयामि परं पीठं जिनस्नाये भक्तिता। ओम ह्रीं श्री पीठ स्थापनं करोमि। चामर सुदर्पण पीठ कुंभ तालध्वजा तप निवारक भूषिताग्रि वर्धस्य नंदे जय पाठ पदाभिलिभि सिंहासने जिन भवन्ते श्रयामि। वृष्वादिषु वीरान्तान् जन्माप्तौ जिनचर्चितान् स्थापयामि अभिषेकाय भक्त्या पीठे महोत्सव। ओम ह्रीं श्री धर्तनाथ भगवान पांडुशिला पीठे सिंहासने तिष्ठ तिष्ठ तिष्ठ। हे भगवान नमोस्तु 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 भगवान। तीर्थे कृष्णे परिवर्य विधौ सुरेन्द्र क्षीराब्धिवारिभिरपूरयदुग्धकुम्भं तास्यां दृशानिव विभावयथार्णीयान् संस्थापयि कुसुम चन्दन भूषिताग्रान् शातकुम्भे कुम्भोधान् क्षीराब्धिस्तु पूरितान् स्थापयामि जिनस्नाने चन्दनादि सुचर्चितान्। ॐ ह्रीं चतुष्कोणेषु चतुष्कलश स्थापनं करोमि। भर सुरे परमादिगानै वादित्रे पुरे जयेश कला प्रशस्तै उद्गीयमान जगति पतिकीर्तिमेनां पीठस्थलीं वसुविधा चर्योल्लसामि। ॐ ह्रीं स्फुटिताय जिनाय अर्घं निरपामिति स्वाहा। जय गणैरपि तप्त गत्वापि भक्तिवशदा परमादिदेव त्वं सीय कल्मष गणोन् मथनाय देव शुद्धोदके रविनयामि महाभिषेकम्। ॐ ह्रीं श्रीं क्लीं ऐं अर्हं वं मं हं शं तं पं वं वं मं मं हं हं सं सं तं तं पं पं झं झं झीं झीं छीं छीं। द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमोरते भगवते श्रीमते पवित्रतल्यनुचति स्वाहा। तीर्थोत्तम भवै नीरै क्षीरवादिरूपकै स्नप्यामि सुजन्माप्तान् सर्वार्थ सिद्धितान्। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिन स्नापमिति स्वाहा। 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 सकल भुवननाथं तव जिनेन्द्रं सुरेन्द्रै रविष्टमाप्तं स्नातकं स्नाप्य यद्विश्वाराधिता प्रधातु भुक्ति सन्मुक्ति लक्ष्मी। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिन स्नापमिति स्वाहा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिन स्नापमिति स्वाहा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिन स्नापमिति स्वाहा। ॐ ह्रीं रं सुंदर शरीर विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। जलन स्वामते स्वाहा। ॐ ह्रीं रं सुगंधित बपु विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। जलन स्वामते स्वाहा। ॐ ह्रीं रं स्वेद्रहित विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। जलन स्वामते स्वाहा। ॐ ह्रीं रं मलमूत्रहित विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं हितमित वचन सहित विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं अतुलबल विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं श्वेतरक्त विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं अष्टाधिक सहत लक्षण विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं समचतुर्संस्थान विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं वज्रविषम नारसहनन विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं सुविक्षता विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं आकाश गमन विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं चतुर्मुख विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं दया दृष्टि विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। जलन स्वामते स्वाहा। ॐ ह्रीं रं उपसर्ग रहित विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं कबलाहार रहित विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। जलन स्वामते स्वाहा। ॐ ह्रीं रं संपूर्ण कला विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं नक्केश वृद्धि रहित विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। जलन स्वामते स्वाहा। ॐ ह्रीं रं अपलक दृष्टि विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। जलन स्वामते स्वाहा। ॐ ह्रीं रं छाया रहित विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं सर्वभाषा विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। जलन स्वामते स्वाहा। ॐ ह्रीं रं मैत्री भाव विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। जलन स्वामते स्वाहा। ॐ ह्रीं रं दिशा निर्मलता विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं निर्मल आकाश विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। जलन स्वामते स्वाहा। ॐ ह्रीं रं सर्व ऋतु फलित विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं निर्मल भूमि विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं स्वर्ण कमल विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। जलन स्वामते स्वाहा। ॐ ह्रीं रं सुगंधित पवन विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं जयध्वनि विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय नमः। जलन स्वामते स्वाहा। ॐ ह्रीं रं गंधोदक वृष्टि विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं कंटक भूरहित विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं पंच आश्चर्य विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं धर्म चक्र विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं अष्टमंगल विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं अशोक वृक्ष विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं सिंहासन विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं भामंडल विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं छत्रत्रय विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं चतुष्षष्टि चामर विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं पुष्प वृष्टि विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं दुन्दुभि विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं दिव्य ध्वनि विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं अनंत ज्ञान विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं अनंत दर्शन विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं अनंत सुख विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं अनंत बल विशेषण युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं अवधि ज्ञान बुद्धिरिद्युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं मने प्रज्ञान बुद्धिरिद्युक्त श्री मुनीश्वरनाथ जनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ। ह्रीं अरं केवल ज्ञान बुद्धिरिद्युक् श्री मनुष्यनाथ जनेन्द्राय नमः। शुभंति स्वाहा। ॐ ह्रीं अरं बीज बुद्धिरिद्युक् श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभंति स्वाहा। ॐ ह्रीं अरं कोष्ठ बुद्धिरिद्युक् श्री मनुष्यनाथ जनेन्द्राय नमः। श्री मनुष्यनाथ जनेन्द्राय नमः। शुभंति स्वाहा। ॐ ह्रीं अरं दूरस्वादित्य बुद्धिरिद्युक् श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभंति स्वाहा। ॐ ह्रीं अरं दूरघ्राणत्य बुद्धिरिद्युक् श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभंति स्वाहा। ॐ ह्रीं अरं दूरदर्शित्य बुद्धिरिद्युक् श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभंति स्वाहा। ॐ ह्रीं अरं दूरश्रवणत्य बुद्धिरिद्युक् श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभंति स्वाहा। ॐ ह्रीं अरं दशपूर्वित्य बुद्धिरिद्युक् श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभंति स्वाहा। ॐ ह्रीं अरं चतुर्दश पूर्वित्य बुद्धिरिद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभंति स्वाहा। ॐ ह्रीं अरं अष्टांग महानिमित्त बुद्धिरिद्युक् श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभंति स्वाहा। ॐ ह्रीं अरं प्रज्ञा श्रवण बुद्धिरिद्युक् श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभंति स्वाहा। ॐ ह्रीं प्रतीक बुद्धिरिद्युक् श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभंति ॐ स्वाहा। ह्रीं अरं बाधानाथ जनेन्द्राय नमः। जलन शुभंति स्वाहा। ॐ ह्रीं लघ्वा विक्रियारिद्युक् श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभंति स्वाहा। ॐ ह्रीं गरिमा विक्रियारिद्युक् श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभंति स्वाहा। ॐ ह्रीं प्राप्ति विक्रियारिद्युक् श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभंति स्वाहा। ॐ ह्रीं अरं पराक्रम विक्रियारिद्युक् श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभंति स्वाहा। ॐ ह्रीं अरं ईशत्व विक्रियारिद्युक् श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभंति स्वाहा। ॐ ह्रीं अरं भाष्यत्व विक्रियारिद्युक् श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभंति स्वाहा। ॐ ह्रीं अप्रतिघात विक्रियारिद्युक् श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभंति स्वाहा। ॐ ह्रीं अंतर्ध्यान विक्रियारिद्युक् श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभंति ॐ स्वाहा। ह्रीं कामरूप विक्रियारिद्युक् श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभंति ॐ स्वाहा। ह्रीं अरं नवस्थलगामी चाणिद्युक् श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभंति स्वाहा। ॐ ह्रीं अरं जलचारण क्रियारिद्युक् श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभंति स्वाहा। ॐ ह्रीं अरं जङ्घाचारण क्रियारिद्युक् श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभंति स्वाहा। ॐ ह्रीं अरं फलपुष्पत्र चाणिद्युक् श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभंति स्वाहा। ॐ ह्रीं अग्निधूम चाणिद्युक् श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभंति स्वाहा। ॐ ह्रीं अरं मेघधारा चारणिद्युक् श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभंति स्वाहा। ॐ ह्रीं अरं तन्तु चारणिद्युक् श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभंति स्वाहा। ॐ ह्रीं अरं ज्योतिष चाणिद्युक् श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभंति स्वाहा। ॐ ह्रीं अरं मरुच्चारण निद्युक् श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभंति स्वाहा। ॐ ह्रीं अरं घोर घोर तपर मरुच अग्नि ॐ ह्रीं उग्र तपरिद्युक् श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभंति स्वाहा। ॐ ह्रीं अरं दीप्त तपरिद्युक् श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभंति स्वाहा। ॐ ह्रीं अरं तप्त तपरिद्युक् श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभंति स्वाहा। ॐ ह्रीं अरं महातपरिद्युक् श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभंति स्वाहा। ॐ ह्रीं घोर तपरिद्युक् श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभंति ॐ स्वाहा। ह्रीं घोर पराक्रम तपरिद्युक् श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभंति स्वाहा। ॐ ह्रीं अघोर ब्रह्मचर्य तपरिद्युक् श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभंति स्वाहा। ॐ ह्रीं अरं मन वचन काय त्रियुग श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभंति स्वाहा। ॐ ह्रीं अरं अमृष औषधियुक् श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभंति स्वाहा। ॐ ह्रीं अरं छैल औषधियुक् श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभंति स्वाहा। ॐ ह्रीं अरं जल औषधियुक् श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभंति स्वाहा। ॐ ह्रीं अरं मल्ल औषधियुक् श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभंति स्वाहा। ॐ ह्रीं विप्रस औषधियुक् श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभंति स्वाहा। ॐ ह्रीं अरं सर्व औषधियुक् श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभंति स्वाहा। ॐ ह्रीं अरं मुख निर्विसृद्युक् श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभंति स्वाहा। ॐ ह्रीं अरं दृष्टि निर्विसृद्युक् श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभंति स्वाहा। आ जाएं, वापस आ जाएं आप। 8 कलश हैं, बड़ी श्रद्धा भक्ति के। श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभंति स्वाहा। ॐ ह्रीं अरं दृष्टि विसृद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभंति स्वाहा। आप इस तरफ सर को। विसृद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभंति स्वाहा। ॐ ह्रीं अरं मधुस्राविरसृद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभंति स्वाहा। ॐ ह्रीं अरं अम्रस्राविरसृद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभंति स्वाहा। ॐ ह्रीं अरं सर्पीस्राविरसृद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभंति स्वाहा। ॐ ह्रीं अरं अक्षीण महानसृद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभंति स्वाहा। ॐ ह्रीं अरं अक्षीण महालयऋद्धियुक्त श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभंति स्वाहा। जो बाद में आए हैं कि नहीं। ॐ ह्रीं श्रीं क्लीं ऐं। अर्हं वं मं हं शं तं पं वं वं मं मं हं हं शं शं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां द्रीं द्रीं द्रावै द्रावै नमृते भगवते श्रीमते। ॐ ह्रीं क्रों मं पापं खण्डय खण्डय जय जय दय दय पच पच पचय पचय। ॐ नमो अर्हं झं झीं छीं हं शा जं वं ह्रा या शा छां छीं छूं छे छै चौं चौं छों छों छं छा छीं ह्रां ह्रीं ह्रूं ह्रीं ह्रौं ह्रों ह्रों ह्रं ह्रा द्रां द्रीं द्रावै द्रावै नमो हृते भगवते श्रीमते ठाठ अस्माकं भारतवस्मे धृते आचार्य मुनि आर्यका छुल्लक छुल्लिका संघ है समस्त आरोग्यार्थम श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु स्वाहावस्माकं कार्यसिद्ध्यार्थं सर्वनुवार्थं श्रीमद्भगवत अर्ह सर्वक परमेष्टि परम पवित्राय नमो नमः। अस्माकं श्रावक श्रेष्ठ श्रीमती मीना जी जैन श्रीमान मयंक जैन जन्मदिन की बहुत बहुत मंगलमय शुभकामना, सुख शांति समृद्धि आरोग्य मंगल। श्रीमती पलक जी, अभ्यास जी, अंकित जी, स्वाति जी, नवीन जी, नायरा जी, सोहना जी, समस्त दिल्ली परिवार के लिए बहुत बहुत मंगलमय शुभकामना। श्रेष्ठ रमेश जी, मनोरमा जी, विशाल जी, श्रद्धा जी, विराग जी, विधान जी, पाटनी परिवार तामसा नांदेड़ के लिए बहुत बहुत रश्मि जी, पारस जी, मनीषा जी, स्वप्निल जी, समस्त परिवार शुभकामना। श्रावक श्रेष्ठ श्रीमान आदिश प्रसाद जी, श्रीमती कुंती देवी जी, श्रीमान नीरज जी, श्रीमती नीतू जी, प्रवेश जी, श्रीमती मीता जी, सार्थक जी, हर्षिता जी, संभव जी, रौनक जी, विकास जी, मोनिका जी, अर्पित जी, पलक जी, दिल्ली परिवार के लिए मंगलमय शुभकामना। श्रावक श्रेष्ठ श्रीमान अलका जी, श्रीमती अलका जी, नागेन जी, अक्षय जी, वेदिका जी, अर्णव जी, आस्था जी, अभय जी, अगदा जी, श्रेया जी, आर्य जी, संबर जी, अरहम जी, निपाणी परिवार के लिए बहुत बहुत मंगलमय शुभकामना। श्री इष्टिता जैन जावे में मांगलिक कार्य शुभकामना। संजीव जी, रीना जी जन के लिए बहुत बहुत शुभकामना। जिनेन्द्र जी, प्रेमलता जी विवाह वर्षगांठ की बहुत बहुत मंगल। जिनेन्द्र जी, प्रेमलता जी विवाह वर्षगांठ की मंगलमय शुभकामना। मेरठ निवासा चंद्रशेखर जी, श्रीमती वर्षा जी, आदित्य जी, विराज जी, मनोज जी, संगीता जी, विनोद जी, अश्विनी जी, स्वाति जी, राजा जी, कुमार समण कुमार जी, उदयगिर अर्णव जी, हर्ष जी, उदयगिर परिवार पुणे के लिए शुभकामनाएं। यश विजय जी, गौरव जी, कविता जी, चारू जी, मेरा जी, दिल्ली परेश नरेशन जी, श्रीमती सावित्री, सूरज जी, अर्णव श्लोक जी, नमन जी, पूनम जी, समस्त मुंबई परिवार के लिए बहुत बहुत मंगलमय शुभकामना। श्रावक श्री मीठी जैन लखनऊ जन्मदिन की बहुत बहुत मंगल। आराध्या जैन कानपुर जन्म शुभकामना। कपूरचंद जी, श्रीमती प्रमोद देवी जी विवाह वर्षगांठ शुभकामना। पुष्पा जी, पदमचंद जी दोषी पाली मारवाड़ के लिए मंगल श्याम। मयंक जैन जन्मदिन की बहुत बहुत मंगलमय शुभकामना। और कमला रानी जी पत्नी राजेंद्र कुमार जैन पटियाला पंजाब के लिए शुभकामना। अशोक कुमार जी, मधु जी जैन समस्त परिवार अलवर के लिए बहुत बहुत मंगल। श्री शांति भट्टारक पाद प्रसादा सद्धर्म श्री बालायु आरोग्य अभिवृद्धिरस्तु सद्धर्म सशिष्य पर स्वर्गा प्रजंतुना। ओम ऋषवाद श्री वर्धमान पर्यंता चतुर्विंशति अरंत भगवंता सर्वज्ञ परमंगल नाम दया समस्त शांति आरा परिवार मित्र च सिद्धिं तन्वन्तु सद्धर्म अर्षमित्र च सिद्धिं प्रच्छन्तु नः। ओम नमरते भगवते श्रीमते श्रीमत् मासितंकराय श्रीमद रत्न तिरुपाय दिव्य तेजमूर्ते प्रभा मंडल मंडिताय द्वादश गण शतानंद चतुष्टय सहिताय समोसरण केवल ज्ञान लक्ष्मी सुभिता अष्टादश दोष षट्चत्वारि गुण सहिताय परमेष्टि परम प्रत्याय सम्यक ज्ञान स्वयं वे सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रिलोकमय व्याप्त अनंत संसार चक्र परिमर्दनाय अनंत ज्ञान दर्शन भी सुखदाय त्रिलोक वसंकराय सत्य ज्ञानाय ब्रह्मण पुरत मंडल मंडिताय ऋषि आरिका श्रावक श्राविका प्रमुख चतुर संगोपसर्ग विनाशनाय घाति कर्म शंकराय अजरा अस्माकम श्रावक श्रेष्ठ श्रीमती मीना जी जैन श्रीमान मयंक जी जन्मदिन की बहुत बहुत मंगलमय शुभकामना। श्रीमती पलक जी, अभ्यान जी, अंकित जी, स्वाति जी, नवीन जी, नायरा जी, सोहेना जी, दिल्ली परिवार शुभकामना। श्रेष्ठ रमेश जी, मनोरमा जी, विशाल जी, श्रद्धा जी, विराग जी, विधान जी, पाटनी तामसा नांदेड़ के लिए शुभकामना। रश्मि जी, पराज जी, मनीष जी, स्वप्निल जी, समस्त महाराष्ट्र परिवार के लिए शुभकामना। श्रेष्ठ श्रीमती कुंती देवी जी, आदिश प्रसाद जी, नीरज जी, नीतू जी, प्रवेश जी, मीता जी, विकास जी, मोनिका जी, सार्थक जी, हर्षिता जी, संभव जी, रौनक जी, अर्पित जी, पलक जी, दिल्ली परिवार के लिए बहुत बहुत मंगल शुभकामना। श्रेष्ठ जिनेन्द्र प्रेमलता जी, मेरठ विवाह वर्षगांठ की बहुत बहुत मंगल शुभकामना। ईशिता के लिए जाबे मांगलिक कार्य तो मंगल शुभकामना। संजीव जी, रीना जी के लिए बहुत बहुत। श्रीमती अलका जी, नागेन जी, अक्षय जी, वेदिका जी, अर्णव जी, आस्था जी, अभय जी, अगदा जी, श्रेया जी, आर्य जी, संबर जी, अरहम जी, नेपाणी परिवार के लिए बहुत बहुत मंगलमय शुभकामना। श्रेष्ठ मीठी जैन लखनऊ जबलपुर जन्मदिन की बहुत बहुत मंगल। आराध्य जैन कानपुर जन्म कपूरचंद जी, श्रीमती प्रमोद देवी जी विवाह वर्षगांठ की मंगलमय शुभकामना। पुष्पा जी, पदमचंद जी दोषी मारवाड़ पालिका शुभकामना। मयंक जैन जन्मदिन की मंगलमय शुभकामना। दिल्ली निवास कमलोरान जी, राजन जी, पटियाला पंजाब अशोक प्रकार मधु जी जैन समस्त परिवार अलवर के लिए बहुत बहुत। समस्त तीर्थरक्षक, समस्त गौरक्षक, समस्त विधानकर्ता, समस्त मंदिर निर्माता, समस्त गोसाना परिवार के लिए शुभकामना। व्याधिम घनंतो, व्याधिम घनंतो, व्याधिं घ्नन्तु श्री जन विश्वस्माकं सेवकानां सर्व दोष रोग शोक भय पीड़ा विनाशनं भवतु। ओम नमृते भगवते प्रक्षिणा सिद्धोष्कर्मशाय दिव्य तेजमूर्तये नमः। श्री शांतिनाथ शांति कराय सर्व विघ्न प्रनाशनाय सर्वगपत्ति विनाशनाय सर्पर्क छत्रभद्र विनाशनाय सर्वरिष्ट शांति कराय। ओम राम ह्रीं रूं रम रास्य नमः। मम सर्वविघ्न शांतिं कुरु कुरु मस तुष्टिं कुरु कुरु मस पुष्टिं कुरु कुरु स्वाहा। मम कामं रति कामं बलि कामं क्रोधं पापं भैरं च अग्निवायु भयं सर्वशत्रु विघ्नं सर्वोपसर्ग सर्वविघ्नं सर्वाजभयं सर्व दुष्ट भयं सर्व सिंहादि भयं ग्रह भयं दोष व्याधिं डामरं च सर्व परिमंत्रं सर्व आत्मघातं परघातं च शूल रोगम कुक्षि रोगम अक्षि रोगम सरो रोगम जर रोगम हृदय रोगम मधु रोगम कन रोगम फंगस रोगम कैंसर रोगम लंपी रोगम समस्त रोगम च संदर्भारि सर्वजस्सुगो महिष्मारि सर्वासधान विचतुगुल पत्र पुष्प फल मारि सर्वाष्टमारि सर्वक्रूर वैताल साकनी डाकनी भयानि सर्ववेदनीयम सर्वमोहनीयम सर्वासवारि। अस्माकं श्रावक श्रेष्ठ श्रीमान मयंक जैन जन्मदिन की बहुत बहुत मंगलमय शुभकामना। श्रीमती मीना जी जैन, मयंक जैन, श्रीमती पलक जैन, अभ्यास जैन, अंकित जैन, स्वाति जैन, नवीन जैन, नायरा जैन, सोहना जैन, समस्त दिल्ली परिवार के समस्त रमेश जी, मनोरमा जी, विशाल जी, श्रद्धा जी, विराग जी, विधान जी, पाटनी परिवार तामसा नादेड़ के लिए बहुत बहुत मंगल। रश्मि जी, पराज जी, मनीष जी, स्वप्निल समस्त परिवार के शुभकामना। श्रेष्ठ श्रीमान आदिश प्रसाद जी, श्रीमती कुंती देवी जी, नीरज जी, मीतू जी, प्रवेश जी, मीता जी, विकास जी, मोनिका जी, सार्थक जी, हर्षिता जी, अमर जी, रौनक जी, अर्पित जी, अल्पक जी, दिल्ली परिवार के लिए बहुत बहुत शुभकामना। समस्त तीर्थरक्षक समस्त गौरक्षक परिवार से मंगलमय शुभकामना। जिनका जन्मदिन उनके लिए शुभकामना, जिनकी विवाह वर्षगांठ उनके शुभकामना। किसी परिवार को रोगी है, दुखी है, किसी प्रकार से कष्ट में शीघ्र स्वास्थ्य लाभ की मंगल से जो भी टीवी और व्हाट्सएप के माध्यम से ज्ञानोदय की शांति देखते हैं उन समस्त परिवार के लिए बहुत बहुत मंगलमय शुभकामना। अशुभ करजन दुखानी अशुभ करजन दुखानी अशुभ करजन दुखानी दुष्टन कथान मंत्र तंत्र दृष्टि छल चित्र दोषान सर्व दुष्ट देव दाना वीर नह सिंह दोषान सरष्टकुली नागजनित विस्मयानि स्थावर जंगम वृश्चिक सर्पादिकर दोषान षष्ट्याचपति दोषान पक्षत्माटन विद्वेषन मोहन वसीकरण दोषान। ओम ह्रीं सभ्य श्री दिगंबर जन ज्ञानोदय छितनारे सब प्रसिद्धार्थम जगत प्रसिद्धार्थम समस्त निर्माण कानन सन्न संपन्नार्थम चक्रम विक्रम सत्व तेजो बल सौरवी शांति पूरा पूरा सर जीवानंदनम सर जनानंदनम प्रभव्यानंदनम गोकुलानंदनम राजानंदनम रामनगर खेट करबट मट्टा पत्ता और संभानंदनम सर्वानंदनम कुरु कुरु स्वाहा। यस सुखम त्रिश्लोकेषु व्याधि वर्षम वर्जितम अभ्यम चरुगे शस्त्रस्तु विधेयते। श्री शांतिरस्तु शिवमस्तु जयोस्तु आरोग्यमस्तु। अस्माकं श्रावक श्रेष्ठ मयंक जन जन्मदिन की बहुत बहुत मंगल परिवार सुख शांति समृद्धि आरोग्यता की मंगलमय शुभकामना। तुष्टिरस्तु पुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु दीर्घायुरस्तु कुल गोत्र धन धानी सदा संतु सद्धर्म श्री बल आयु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य विद्याण वृत्ताणं रम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य विद्याण वृत्ताणं रम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य विद्याण वृत्ताणं रम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य विद्याण वृत्ताणं रम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य विद्याण वृत्ताणं रम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य विद्याण वृत्ताणं रम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य विद्याण वृत्ताणं रम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य विद्याण वृत्ताणं रम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य विद्याण वृत्ताणं रम सर्व शांतिं कुरु कुरु स्वाहा। आयुर्वल्ली विलासम सकल सुख फलेदल्पम धीरम वीरम चर्चित कीर्तिं सिद्धिं वृद्धिं समृद्धि प्रतिदुच्चै प्रतापम कांतिं शांति समाधि वृतता जगमाम उत्तमाम शांतिधारा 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 संपूजकानां प्रतिपालकानां इतीन्द्र समान तपोधनानां देशस्य राष्ट्रपुरस्य राज्ञ करोतु शांति भगवत जिनेन्द्र करोतु शांति भगवत जिनेन्द्र करोतु शांति भगवत जिनेन्द्र। शांतिनाथ मुनिश्रुतनाथ भगवान की जय।